उपनेत्रमस्ति, मुखमस्ति, पतति। मुखतः पतति। कुतः पतति? मुखतः पतति। फलं कुतः पतति? वृक्षतः पतति। वयं सामान्यतया तः इति प्रयोगः अव्ययरूपेण वयं प्रयोगं कुर्मः। अनन्तरं तत्र पुनः वयम् आवश्यकं चेत् विभक्तिं योजयितुं शक्यते। पञ्चमी विभक्तिः आगच्छति वदति इति पञ्चमी विभक्त्याः कार्यं। तत्र किं कुर्मः? रामशब्दस्य पञ्चमी किं? फिफ्त् इति चिन्तयामः। रामशब्दस्य समं रामात्। फिफ्त् विभक्ति रामात्। कृष्ण कृष्णात् इति आगच्छति। यदा स्त्रीलिङ्गं भवति सीतायाः। सीतायाः सीतायाः पुष्पं स्वीकरोति। रामात् सीता पुष्पं स्वीकरोति। रामस्य समीपे पुष्पम् अस्ति, रामात् स्वीकरोति। सीतायाः पुष्पं रामः स्वीकरोति इति। इदानीं वयं प्लेस् कृतवती किल, अत्र अस्ति इत्येव विभक्तीनां पाठनम् इदानीं नास्ति। अस्तु, कुतः इति पदस्य अर्थं? बालकः गृहतः आगत्य नववादने प्रातःकाले विद्यालये पञ्चपाठान् पठति। कुतः आगत्य पठति? गृहतः आगत्य। कुत्र पठति? कदा पठति? नववादने प्रातःकाले नववादने। कति पाठान् पठति? पञ्चपाठान् पठति। माता मन्दिरतः गृहमागत्य किं ददाति? प्रसादं ददाति। कति फलानि ददाति? पञ्चफलानि ददाति। कुत्र ददाति? गृहे ददाति। माता मन्दिरतः आगत्य गृहे पञ्चफलानि ददाति इति। कुतः इति पदस्य पतति इति पदम् आगच्छति। तत्र विभक्ति मध्ये आगच्छति। तः भगिनीतः पुस्तकं, सरल सम्भाषणार्थं सुलभं। भगिनीतः पुस्तकं स्वीकरोमि, महोदयतः जलं स्वीकरोमि, पितामहीतः वस्त्रं स्वीकरोमि, पितामहतः समीचीनम्। अनन्तरं सप्तमः एकः अन्तिमः एकमस्ति, किमर्थम्? इदानीं बालकाः बालिकाः सर्वदा पृच्छन्ति, किमर्थम् अहं प्रातःकाले किमर्थम् अहं भोजनं? किमर्थं किमर्थं किमर्थम् इति पदानां प्रश्नस्य अधिकजागरणम् अस्ति। भोजनं खादन्ति सर्वे। किमर्थं किमर्थं भोजनं? आरोग्यार्थं भोजनं करोति। अन्य किमर्थं? सन्तोषार्थं भोजनं करोति। पोषणार्थं भोजनं करोति। अन्य बुभुक्षार्थं भोजनं करोति। अन्य वदामः, शक्त्यार्थं भोजनं खादति, बलार्थं भोजनं खादति, स्वास्थ्यार्थं भोजनं खादति, ध्यानं करोति। किमर्थं ध्यानं करोति? ध्यानं शान्त्यर्थम्। अत्र शान्तिः अस्ति, शान्त्यर्थं करोमि। अन्य फलार्थं करोमि, संतोषार्थं ध्यानं करोमि, शान्त्यार्थं योगम्, आरोग्यार्थं ध्यानं करोमि, अन्य बलार्थं करोमि, स्वास्थ्यार्थं करोमि। किमर्थं? परीक्षां लिखति बालिका। किमर्थं परीक्षां? भवन्तः कृते प्ले स्कूल् परीक्षा नास्ति, तर्हि भगिनी लिखति। किमर्थं परीक्षां? ज्ञान उत्तममेव। उक्तवती ज्ञानार्थमेव लिखति। उत्तमप्रयत्नः। ज्ञानार्थं परीक्षां लिखति। अन्य किमर्थं परीक्षां? ज्ञानार्थं लिखति, शीघ्रम् उद्योगार्थं लिखति। परीक्षाम् उत्तम अङ्कानि प्राप्नोति, उत्तम उद्योगं प्राप्नोति। उद्योगार्थं परीक्षां लिखति। अनन्तरं धनसम्पादनार्थं परीक्षां लिखति। विदेशगमनार्थं, गृहगमनार्थं, विदेशगमनार्थं पठति। विदेशगमनार्थं परीक्षां लिखति। सहोदरः उद्योगं करोति, प्रसाद महोदय उद्योगं करोति। महोदयः उद्योगं, किमर्थम् उद्योगं करोति?
धनार्थं करोति वदामः आनन्दार्थं धनसम्पादनं करोति उद्योगं कुटुम्बरक्षणार्थम् उत्तमं कुटुम्बरक्षणार्थम् उद्योगं करोति सन्तोषार्थम् उद्योगं करोति सेवार्थम् उद्योगं करोतु महोदय वयं सर्वे सेवार्थमेव कुर्मः अस्तु सेवार्थम् उद्योगम् उत्तमविषयः अतः एव वदामि उत्तमं सेवार्थम् उद्योगं करोति अन्य वर्कहोलिक क्या बोलते हैं वर्कहोलिक किं वर्कहोलिक सर्वदा कार्यमेव कुर्वन्ति एतादृशजनाः तादृशपदं संस्कृते न मिलति एव अन्वेषणेव धनसम्पादनार्थं करोति कुटुम्बनिर्वहणार्थं करोति गृहनिर्माणार्थं करोति धनसंरक्षणार्थं करोति वृद्धाप्यकाले धनस्य आवश्यकार्थं करोति पुत्र्याः विवाहार्थं करोति देशरक्षणार्थं करोति अटनार्थं यात्रार्थं धनम् उद्योगं करोति पत्नी सुखार्थं पत्न्याः सुखार्थं पत्नी किमर्थं सम्पादनं कुटुम्बसंवर्धनं पत्न्याः कृते पत्न्याः कृते कोऽपि न कुर्वन्ति कुटुम्बसंरक्षणार्थं किल स्वसुखार्थं करोति उत्तमम् एवं किमर्थम् इति कार्यं चिन्तनं विना कार्यं न कुर्मः अतः संस्कृतं किमर्थं पठन्ति भवन्तः सर्वे ज्ञानार्थं पठति अन्यत् संभाषणार्थं पठति अन्यत् भागवत पठनार्थं पठति उत्तमं वेद अध्ययनार्थं पठति उत्तमम् आत्मवर्धनार्थं पठति उत्तमं ज्ञानार्थं पठति संतृप्त्यार्थं पठति शान्त्यार्थं पठति श्लोकपठनार्थं पठति उच्चारणार्थं पठति भाषा ज्ञानार्थं पठति यत् कण्ठसिद्ध्यार्थम् उच्चारणसिद्ध्यार्थं पठति श्लोकपठनार्थं पठति पूजार्थं पठति अनन्तरम् आनन्दार्थं पठति मम विषयः आनन्दमेव आनन्दार्थं मात्रमेव संस्कृतपठनं संस्कृतकार्यं कारणमस्ति तेन मम इत्युक्ते बहूनि मित्राणि अहं अनुराग्यार्थं पठति अरे तत्र बहु अर्थं पठति इति वदतु अर्थं पठति अत्र आनन्दं वयम् ईश्वरस्य कृते पूजां कुर्मः अत्र किं किम् आवश्यकम् इति वदामः ज्ञानम् आवश्यकम् वदामः अनन्तरं तृप्तिः आवश्यकम् अस्ति इति वदामः अनन्तरं विषयत्रयम् एव अस्ति आनन्दं तृप्तिः आवश्यकम् इति पठामः वैराग्यं निमित्तं पूजां कुर्मः सन्तृप्त्यार्थं कुर्मः ज्ञानार्थं कुर्मः वयं यदा वयं पूजां कुर्मः ज्ञानार्थं मात्रं न किञ्चित् वयः आफ्टर् 50+ वैराग्यम् आवश्यकम् इदं न मम इति दृष्टिः मनसि यत् मम समीपे अस्ति किन्तु इदं न मम इति चिन्तनमपि आवश्यकम् धनम् आवश्यकं तृप्तिः इति न भवति सन्तृप्त्यार्थं वयं प्रार्थनां कुर्मः तृप्तिः इति एतद् पायिण्ट् नास्ति गृहम् आगच्छति कोटिरूप्यकं गृहम् आगच्छति पुनः अन्य इतोपि एक भवनम् आवश्यकम् इतोपि एक पठनम् आवश्यकम् इतोपि एक वज्रवैडूर्यम् आवश्यकम् तत्र एक किञ्चित् एतत् तलं गच्छामः तत्र अस्माकं कृते वैराग्यम् आवश्यकम् सन्तृप्त्या वैराग्यमपि आवश्यकम् इति पाठनं मनसि कुर्मः तदर्थमेव संस्कृतं तत्र समर्पणभावः आवश्यकः यतोपि अहम् उक्तवती किल आरम्भे कार्यं कुर्मः समर्पणेन कुर्मः येनो तानो यदा अहं पत्नी अस्मि
इति न भवति। कारणम् ईश्वरः अस्मिन् जन्मनि अस्मान् सर्वत्र एक कुटुम्बे स्थापितवान्। अग्रिमजन्मनि किं भवति इति अहं न जानामि। कोऽपि जानन्ति वा? कोऽपि न जानन्ति। किन्तु यद् आनन्दं प्राप्नुमः मम जीवनम् उत्तमजीवनम् अस्ति इति तादृश सत्सङ्गार्थं संस्कृतकार्यम् इति वयं चिन्तयामः। तर्हि भवन्तः सर्वे अपि किमपि पठितः परीक्षा लिखितवन्तः वा? परीक्षां किमपि लिखितवन्तः वा? किं किं लिखितवन्तः? प्रवेशः उत्तमं, गीतासोपानम् उत्तमं, कोविदा उत्तमम्, अन्यत् यदा भवन्तः कोविदा समापितवन्तः यथा पठनं नूतनतया आगच्छन्ति तेषां कृते लघु लघु बिन्दून् वयं भगिनी वदति इदानीं गीता भगवद्गीता पारायणं सामान्यतया सर्वे अपि कुर्वन्ति किल सामान्यतया पुस्तकस्पर्शनं किञ्चित् उद्घाट्य एकं वा श्लोकद्वयं वा वयं पठामः जीवने तद् निश्चयेन आवश्यकं पारायणम् आवश्यकं पठनं प्रतिदिनम् एकं श्लोकम् अर्थम् अवगच्छति वा न यदा इदानीं सप्तमी विभक्ति समाप्तमस्ति धर्मक्षेत्रे कुरुक्षेत्रे इति अस्ति तत्र सप्तमी विभक्ति समाप्तमस्ति किल धर्मक्षेत्रे कुरुक्षेत्रे इति पदद्वयमस्ति सप्तमी विभक्तिं सूचयति तस्य अनवसर ट्रान्स्लेशन् अपेक्षा भवति अतः तद्मात्रं न भगवद्गीता पठनेन आत्मशुद्धिः भवति तत्र पूर्ण अर्थम् अर्जुनः अपि न प्राप्तवान् अर्जुनः अपि पूर्णम् अर्थं ज्ञात्वा कार्यं न कृतवान् विश्वासः सः कृष्णः उक्तवान् अहं किमपि पृष्टवान् सः किमपि उक्तवान् कार्यं कुरु इति एव उक्तवान् अतः अहं तत्कार्यं समापयामि इति एव तत्र स्वजीवने आचरितुं बहु जन्मानि स्वीकरोति चेदेव तस्य स्पर्शनं भवति भगवद्गीतायाः स्पर्शनं बहु पुण्यजनानां कृते एव तत् प्राप्नोति स्पर्शनं तस्य उद्घाटनं तस्य श्लोकस्य वचनं तस्य जीवने आचरणम् इति सर्वमपि भगवद्गीतायां विशिष्टविषयः अस्ति तत्र गीता द्वारा संस्कृतमपि पठितुं शक्यते तत्र विभक्तीनां पाठनं भवति हिन्दिः विषये भवति तत्सर्वं विहाय एकैकस्य श्लोकस्य अर्थम् अवगम्य सप्तशतश्लोकानां वाचनं कण्ठस्थीकरणं करोति बहु उत्तमं न शक्यते पारायणं करोति उत्तमम् एकश्लोकस्य आचरणं करोति जीवने बहु अस्ति अहं सर्वदा स्मरामि यदा चिन्मयाद्वारा एव मम पुत्र्याः वर्गमासीत् बालविहारः मम कृते 13 वर्षानन्तरं पुत्री जाता 13 वर्षं शीर्षासनं कृत्वा एव पुत्रीं प्राप्तवती तावत् कष्टं कृत्वा पुत्रीं प्राप्तवती सा तु यदा पञ्चवयः अभवत् चिन्मया विद्यालये चिन्मया भगवद्गीता पारायणम् अद्य आयोजनं कृतवती अहं पठितुं जानामि देवनागरी लिपिमपि जानामि कारणेन तस्याः कारणेनैव तत्र आगतवती तदनन्तरं तत्र श्रुत्वा यदा अहं संस्कृतं प्रति आगतवती अस्माकं पद्मकुमार महोदयः इति भवति तस्य प्रवचनानि अत्युत्तमं भवति आन्लैन् द्वारा अपि अस्ति सप्ताहे एकदिनं प्रवचनं करोति तस्य वस्तुतः मलयाळी अस्ति केरलातः अस्ति अत्युत्तमं प्रवचनं सर्वम् अन्तरङ्गे विद्यमान अन्तरङ्गे स्थापितवान् अस्ति तदा अहं स्वीकृत्य मम इष्ट एकं श्लोकमस्ति अद्वेष्टां सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कारः समदुःखं रक्षमि प्रतिदिनम् अहं तस्य एतद् अध्ययनं करोमि पुनः पुनः चिन्तयामि अहं तादृशं भवितुम् इच्छामि तदा अस्माकं मुखः दर्पणः कुटुम्बे यदा पतिपत्नी वा भवतु सहोदरसहोदरी वा भवतु मित्रमित्रं वा भवतु अस्माकं मुखः दर्पणः अहम् असामि दर्पणम् अस्ति अहं किं करोमि तदपि अतः सर्वत्र सर्वे भवन्तु सुखिनः इति वचनेन न भवति अन्तरङ्गे तद् भवति चेत् अस्माकं सम्पादनं जीवनं समयः सर्वमपि सार्थकं भवितुं तद् आवश्यकम् अतः मम बहु इष्टं रामः अस्ति सः अद्वेष्टः सः स्तरं न दृष्टवान् एषा पक्षी अस्ति एषा
नाविकः अस्ति, एषा चिक्रूडा अस्ति इति भेदमेव न दृष्टवान्, सर्वत्र समरसतां दृष्टवान्, तस्मिन् विद्यमानजीवमेव दृष्टवान् किल। एका अहल्या अस्ति, एका शिला अस्ति, तस्य स्पर्शनेन एव जीवनं प्राप्तवान्, सा पुनर्जीविता अस्ति, तावत् शक्तिः तस्य मनसि अस्ति। वयं रामः एव भवितुं प्रयत्नं कुर्मः, अस्मिन् जन्मनि न, इतोपि कति जन्म भवति न जानामि, किन्तु रामस्य एकगुणम् अहं स्वीकर्तुं शक्नोमि, अद्वेषं, द्वेषं विना अहं जीवनं करोमि, द्वेषं तु जनाः कुर्वन्तु, अहं न करोमि इति एकं वा सङ्कल्पम्, एकविषयं वयं स्वीकर्तुं शक्नुमः। रामस्य कृष्णस्य गुणः अस्ति, सः वदामः सः चौर्यं करोति, 16,000 महिलानां न, तद् तेषां मनसि अस्ति, प्रीतिभावः अस्ति। इदानीं यत् चषकः अस्ति, मम पुत्री किं करोति इत्युक्ते नूतनचषकम्, इदानीं सा 27 वयः, नूतनचषकः प्राप्नोति, सा क्रीणाति चेत् समीपे स्थापयित्वा निद्रा, ಅದು कति दिनानि सा स्थापयति, बाल्यकालतः तस्य पादरक्षां क्रीणाति, तस्य पार्श्वे स्थापयित्वा एव निद्रां करोति। इत्युक्ते मम मम इति भावः एकः भक्तिभावः, मम जनाः, अत्र ममकारः आवश्यकः, मम देशः, मम पुत्रः, मम मित्रम्, अन्यस्य गृहं गत्वा मम गृहम् इति न वदामि किल, मम गृहं, मम देशः इति, मम इति ममकारं कृष्णस्वरूपम्। वयं सामान्यतया इदानीं मध्ये मध्ये प्रवचकाः आगत्य नवनीतं चोरयति, सः चोरः अस्ति, सः 16,000 महिलाभिः न, 16 महिलाभिः मनसि सः स्थितः, यद् प्रीतिकरमस्ति तादृशजीवनं साधयति, तस्य उत्तमगुणान् वयं प्रकटनं कर्तुम् ईश्वरः अस्माकं कृते दत्तवान्। एकः व्यासः, एकः वाल्मीकिः। वाल्मीकिः कस्मिन् यूनिवर्सिटि मध्ये पठितवान् नास्ति, वयं तु जानीमः, अस्मिन् काले आसीत् वा न वा इति अहमपि न जानामि, वयं कोऽपि न जानीमः। एकः ऋषिः आगतः, मार्गे वनं प्रति गतवान्, सः चोरः, रत्नाकरनाम्ना आसीत्, चोरः मार्गजनानां कृते धनम् अपहरति, तेषां सर्वं कोलाहलं कारयति, तस्य मांसभक्षणं करोति, तादृशजीवनम् आदिवासीजीवनं, वनवासी जीवनमासीत्। एकः आगतवान् महापुरुषः, नारदः गतवान्, अरे भवतः जीवनस्य एकं लक्ष्यमस्ति, तद् लक्ष्यं भवतः कारणेन किमपि जायमानमस्ति, भवान् वदतु, राम राम इति जपं करोतु। सः तस्मिन् विषये एषः उत्तमं वदति वा अनुत्तमम् अनवसरं वदति वा इति न चिन्तितवान्। एकः कोऽपि नगरात् आगत्य मम कृते उक्तवान्, मम कारणेन लोकसंरक्षणं भवति, लोकस्य प्रयोजनं भवति इति सः यदा चिन्तितवान्, राम इति पदं तस्य मुखे न जातम्। इति कारणेन सः आदिवासी अस्ति, लघुबालकः अस्ति, राम इति लाम इत्येव लकारस्य प्रयोगः करोति, राजु लाजु इत्येव वदन्ति किल, अतः तस्य मुखेपि रकारस्य नास्ति। तदा सः चिन्तितवान्, मरः इत्युक्ते अपि वृक्षः एव, मरम् इति वद, मरः इत्युक्ते तमिळ् भाषायां वृक्षः इति अर्थं, संस्कृतपदमस्ति। मरा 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 राम, यदा यदा मरं पश्यति भवान् जपं करोतु। अत्र वने सहस्राधिक वृक्षाः सन्ति, मरा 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 राम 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 इति कोटिशः जपं कृतम्। अत्र वाल्मीकि तस्य उपरि पिपीलिकायाः दुर्गं निर्मातं, तदपि सः न चिन्तितवान्, लोकस्य कृते मया किं करणीयम्, एतत् जपकारणेन किं करोमि इति चिन्तनं तस्य आसीत्। पिपीलिकायाः बाधा, इदानीम् अस्माकं मस्तकः आगच्छति, हिट् स्थापयामः किल, तद् सः न चिन्तितवान्, लोकसमर्पणं करोमि, किं करोमि चिन्तितवान्। वाल्मीकितः बहिरागतवान्, तत् पिपीलिकानां गृहम् आसीत् इति कारणेन तस्मिन् गृहे सद्भाः वासं कृतवन्तः, तदपि सः न दृष्टवान्, तस्मिन् विषये न चिन्तनं कृतवान्। यदा सः तस्मात् बहिरागतवान्, रामायणस्य लेखनं तस्य कस्मिन् यूनिवर्सिटि मध्ये न पठनीयम् इति न, पठितव्यं, मम कारणेन लोकस्य कृते किं प्रयोजनं। लोकः इत्युक्ते पूर्णप्रपञ्चं मम लोकः न, मम गृहं, मम आरोग्यं, मम गृहं, मम बन्धुगृहं, मम मित्रगृहं, मम परिवारगृहं, मम नगरगृहम् इति विशालं कुर्वन्तः एव अस्माकं सनातनधर्मः अस्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः। अत्र कोऽपि पाकिस्तान् मध्येपि किमपि भवति चेदपि अस्माकं
गच्छतु इति चिन्तयामः किन्तु अयं पापम् इति अस्माकं मनसि अस्ति तदेव भारतीयता भारतधर्मः अस्ति अतः तद् सः अस्ति वेदव्यासः कस्मिन् यूनिवर्सिटि मध्ये पठितवान् इति अहं न जानामि भवतापि न जानीमः सः तु मत्स्यकुलजातः सर्वे वदन्ति संस्कृतं ब्राह्मणस्य भाषा ब्राह्मणाः वा न वा किमपि ब्राह्मणः इत्युक्ते सद्गुणवन्तः एव ब्राह्मणः इति अस्ति तत्सर्वं वयं त्यजामः भेदभावं मम मुखे नास्ति भवतः मुखे नास्ति मम गृहं नास्ति भवतः गृहं नास्ति मध्ये आगतं किन्तु वयं जानीमः इदानीम् इति कारणं पूर्वं वाट्साप् आसीत् वा इदानीं वाट्साप् प्रयोगं कुर्मः उत्तमगुणानि वयं स्वीकुर्मः वेदव्यासः रचितमस्ति महाभारतम् इति अस्ति महाभारते नास्ति इति विषयः प्रपञ्चसृष्ट्यां किमपि नास्ति महाभारते तादृशविषयान् तत्र सैन्टिफिक् अस्ति योगविषये अस्ति ज्ञानदृष्ट्या अस्ति मैनेज्मेण्ट् पद्धति निमित्तम् अस्ति यद्यपि एकं श्लोकं स्वीकृत्य भवन्तः कार्यम् आरम्भं कर्तुं शक्यते तत्र बहवः युवतयः सन्ति भवन्तः आरम्भं कर्तुं रिसर्च् कर्तुं शक्यते एतत् सर्वम् अस्माकं समीपे अस्ति एतत् त्यजामः चेत् अग्रे इदानीं भवन्तः सूपर् ब्रैन् योगः श्रुतवन्तः किम् अस्ति गूगल् मम अस्ति वा शीघ्रं स्थापयतु सूपर् ब्रैन् योगः विदेशजनाः कोटिसः धनं सम्पादयन्तः सन्ति इतः परम् अत्र निश्चयेन तेषां प्रभावः भवति मम जाडुवेदना अस्ति चेत् सूपर् ब्रैन् योगा इस् वेरि गुड् यू कैन् डू इट् रेगुलर्ली देन् यू विल् गेट् द डॉक्टर इति आगच्छति तादृशकालः आगतः किम् अस्ति सूपर् ब्रैन् योगा तत्र भवन्तः पश्यन्तु अहं दृष्टवती take your right hand slowly up and slowly hold your left ear lift your left hand slowly hold your right ear slowly come down up अस्माकमस्ति द्वौपि करणः राइट ब्रेन लेफ्ट ब्रेन अस्माकं नास्ति एकमेव ब्रेन अस्ति ब्रेन इत्युक्ते तत् स्मेताशक्तिः एव अत्र लेफ्ट रैट मध्ये कार्यम् इति वयम् इदानीं रिसर्च् कृत्वा ये वदन्ति वयमपि वदामः यः पादरक्षाम् अत्र एकं तत्र एकं स्थापयति तस्य बुद्धिस्थिरता नास्ति लेफ्ट् सैड् मध्ये इदानीं सैकालजि आगच्छति सैकालजि मध्ये अस्ति एकस्याः मानसिकस्थलम् एवमेवं पादरक्षा स्थापयति अतः लेफ्ट सैड् लेफ्ट ब्रेन् कार्यं न करोति रैट ब्रेन् कार्यं न करोति इति लिखित्वा लज्जाकरविषयः मम गृहस्य विषये अन्यः आगत्य वदति स मम देशस्य विषयः अस्ति मम जनपदस्य विषयः अस्ति प्रतिदिनं यः एतत् करोति तेषां कृते बहु लाभदायकम् अस्ति ब्रेन् कार्यं लेफ्ट ब्रेन् रैट ब्रेन् इति एक्टिविटी अनन्तरं सृजनात्मकं क्रियेटिविटी इति ब्रेन् अस्ति तद्वयमपि एक ब्रेन् मध्ये टु सैड्स् लेफ्ट सैड् रैट् सैड् कार्यं तन्निमित्तं एतत् करोति चेत् एवं गृहिणी करोति चेत् ये कुर्वन्ति तेषां कृते आरोग्यं भवति बाल्यकालात् अभ्यासं करणीयं झटिति गत्वा माता भवती करोतु इति वदति चेत् अस्माकम् एवं किञ्चित् कालानन्तरम् इदानीमेव आरब्धमस्ति किल आर्गानिक् अस्माकं मोदी महोदय आगतवान् इति कारणेन यदा रागी एतत् धान्यस्य विषयम् उपरि गतम् इदानीमेव जानाति मिल्लेट्स् तद् मिल्लेट् कुत्र आसीत् वयं चिन्तयामः एते सर्वे कर्मकराः खादन्तु मम नास्ति इदानीं प्रतिधनिकस्य धनिकः इत्युक्ते तदा माता दत्तवती रागी जावा पोमा कञ्जि कुडिको सोल्रे इति उक्तवन्तः पळैदु सोरु आगतमस्ति अमेरिका मध्ये पळैदु सोरु फर्मेण्टेड् रैस् जलं स्थापयित्वा माता दत्तवती मम कृते अहं खादितवती मम पुरातन अति फ्रिड्ज् मध्ये स्थापयित्वा पिज़्ज़ा खादति मण्णाङ्गट्टि सर्वं खादति अन्नं जलमध्ये स्थापयित्वा फर्मेण्टेड् फुड् खादति चेत् डैजेशन् प्रवर् सम्यक् मम श्वशुरः तु अस्ति 97 इयर्स् ओल्ड् प्रतिदिनम् इदानीमपि खादति अहमपि पिबामि
प्रातःकाले तद् निश्चयेन प्रथमान्नं तदेव अस्माकं सो तद् इदानीं बाटल्स् मध्ये आगच्छन्ति अस्ति पळयसोरु एवम् अपमानकरविषयः वयं त्यजामः ते तत् स्वीकृत्य आचरन्ति चेत् मम गौरवं नास्ति तत्र अहं गच्छामि स्टैलिश् पिबामि सः तत्र फर्मेण्टेशन् कर्तुं किं स्थापितवान् इति अहं न जानामि अत्र जलं मात्रमेव स्थापयामि तत्र सः किं किं स्थापयति एतादृशम् अस्माकं संस्कृतेः लक्षणं वयं ज्येष्ठाः अत्र सन्ति अस्माकं दृढता आवश्यकी अहं मदृशाः यदा उपरि गच्छन्ति अत्र आगच्छन्ति पुनः निश्चयेन आगच्छामि एव मम मुक्तिः न आवश्यकम् इति उत्तमभारतदर्शने मम दृष्टिः अस्ति मोक्षं कृत्वा किं करोमि अहं पुनः अत्र आगच्छामि चेत् उत्तमभारतं द्रष्टुं तादृशभारते उत्तमजन्म प्राप्तवती एतत् ज्ञात्वा संस्कृतकारणेन इतोपि उत्तमभारतम् IIT मध्ये संस्कृतं चलति कारणं किं तस्य रचना अस्ति वैज्ञानिकमस्ति आवश्यकता अस्ति अस्माकम् अस्ति IIT मध्ये संस्कृतं गतम् इत्युक्ते सामान्यजनाः पठित्वा पठनीयमस्ति श्रद्धया पठनीयमस्ति इदानीं नास्ति इति चेत् पुनः कुत्र पठामः फारिनर्स् पाठयन्ति इदानीमेव आरब्धं कृतवन्तः तेन मार्गेण स्वभाषया वयं पठामः संस्कृतमधिकं पठामः अस्माकं परम्परानिमित्तं भवन्तः कोटित्रयं स्थापयति वा न वा ते मम पुत्री कोटिचतुष्टयं सम्पादयितुं योग्या जाता अस्ति तस्याः कृते धनस्य अपेक्षा सा स्वयं करोति किन्तु मम परम्परा विषयं दत्वा न गच्छामि मम दौहित्रः वा मम पौत्रः वा उत्तमः भवति वा तस्मिन् भारते अहं जन्म प्राप्नोमि वा इति चिन्तनं करोमि तादृश सामान्य सरलं विषयः अस्ति वयम् एतत् सर्वं मनसि विधायामः किन्तु संस्कृतं सम्भाषणयुक्तम् अहं पठामि संस्कृतं पठामि सम्भाषणम् इदानीम् IIT मध्ये तेषां कृते सर्टिफिकेट् कोर्सस् अस्ति ते निश्चयेन उद्योगार्थं तद् स्थापयन्ति अधिकं तमिळ्नाडु मध्ये एकं विचित्रं जातम् एका बालिका लण्डन् गतवती हयर् स्टडीस् निमित्तं तत्र सा योजितवती तस्याः मध्ये संस्कृतसम्भाषणं जानामि इति एका भगिनी संस्कृतेन तया सह इण्टर्व्यू कार्यं भवती कुतः आगच्छति किं करोति इति वयम् एतद् आरम्भं कुर्मः एकम् आन्दोलनमेव वयम् आरम्भं कुर्मः सर्वत्र संस्कृतस्य नीत्वा गच्छामः तदा एव अस्माकं सर्वेषामपि एकः आनन्दः आगच्छति अहम् एकां कथां वक्तुम् इच्छामि अत्र एकः बालकः अस्ति कः अस्ति बालकः अस्ति सः अजपालकः गोपालकः नास्ति अजपालकः शब्दं करोति अजः गणः अजपालकः अस्ति सः बालकः प्रतिदिनं गृहतः तस्य कुटीरतः पर्वतं प्रति गच्छति गमनसमये गृहतः अजगणः तस्य पृष्ठतः गच्छति अनन्तरं सायङ्कालं पर्वततः गृहम् आगच्छति सः गणः पुरतः आगच्छति बालकः पृष्ठतः प्रतिदिनं गच्छति आगच्छति सा मध्याह्नसमये बालकः अन्नं खादति तस्य पळयसोरु अस्ति तद् खादति अत्र अजाः तृणं खादति तृणं हरिततृणं भवति ग्रासः भवति ग्रास इति संस्कृतपदम् ग्रासः तद् खादन्ति गृहं प्रति आगच्छति तदा मार्गे पुरातनकालः अहं वदामि बहु पुरातनकालः मार्गे शृणोति बालकः सर्वे बालकाः सम्भाषणं कुर्वन्ति वयम् इदानीं संस्कृतसम्भाषणम् इति वक्तुं शक्नुमः संस्कृतेन सम्भाषणं बालकः चिन्तयति सः अजपालकः नागरिकः नास्ति गुरुकुले सर्वे अपि सम्यक् पठन्तः सन्ति अहमपि पठामि गुरोः इति पृच्छति स्वभाषया पृच्छति गुरुः वदति भवतः हस्तं दर्शयतु सः हस्तं दर्शयति भवतः हस्ते आयुष्रेखा अस्ति धनरेखा अस्ति विद्यारेखा नास्ति सा बालिका वदति अमिताभ बच्चन रेखां जानामि एतां रेखां न जानामि सः वदति एवं भवति विद्यारेखा अस्ति चेदेव सः बालकः बहु दुःखम् अहं पठितुम् इच्छामि रेखाम् अमिताभ बच्चन सर्वं पृच्छति इदानीं किं करोमि सः गच्छति मार्गे एकं लघु शिलाखण्डं स्वीकृत्य
शिलाखण्डः पर्वतः शिलाखण्डः सः शिलाखण्डः तीक्ष्णः अस्ति बहु तीक्ष्णमस्ति तं शिलाखण्डं स्वीकरोति हस्ते एकरेखं रचयति रेखां रचयति सा गच्छति हे गुरु मम हस्ते अस्ति पश्यतु रेखा अस्ति अमिताभ बच्चन् अस्ति चिन्ता नास्ति रेखा अस्ति गुरुः पश्यति हस्ततः तं श्रवति हे किं कृतवान् रेखां किं चितवान् भवान् नास्ति इति उक्तवान् किल अहं रेखां किं चितवान् अरे उत्तमम् आलिङ्गनं करोति तस्य अश्रुः आगच्छति भवतः हस्ते रेखा अस्ति वा नास्ति वा चिन्ता नास्ति मनसि पठामि इति चिन्तयामि श्रद्धा अस्ति विश्वासः अस्ति सः एव आवश्यकमस्ति इति गुरुः अस्ति क्षम्यताम् इति न पृष्टवान् अतः आलिङ्गनं करोति सः वदति इतः परं मम शिष्यः भव इति सः पाठान् पाठयति सः एव अस्माकं पूर्णव्याकरणकर्ता पाणि अस्ति दण्डपाणि नीतवान् इति रेखां किञ्चितवान् इति पाणिना तस्य नाम पाणिनिः इति अस्ति सः ग्रन्थकर्ता अस्ति इदानीं कंप्यूटर् भाषा पाणिनि भाषा अभवत् सः अजपालकः अस्ति तस्य श्रद्धा अस्ति अहं करोमि इति अस्ति तादृशश्रद्धा अस्माकं समीपे अस्ति व्याकरणं लिखामः वा न वा वक्तुं शक्नुमः पठितुं शक्नुमः प्रचारं कर्तुं शक्नुमः तादृश भारतदेशे वयं जन्म प्राप्तवन्तः तादृश मृत्तिकायां वयं भोजनं खादितवन्तः यत् अहं करोमि किं ददामि अहम् अतएव अस्ति किल गीतमिदानीं वयं नैज्यं सर्वं ददाम्यहम् इति तादृशवीराः जन्म प्राप्तवन्तः तादृशशूरभूमिः अस्ति तत्र वयं जन्म प्राप्तवन्तः तदपि संस्कृतकुटुम्बे वयं सर्वे मिलामः अस्माकं शक्तिः आनन्दपूरितमस्ति सन्तोषेण वक्तुं शक्यते इदानीं घण्टाद्वयम् अत्र उपविष्टवन्तः मम विद्यालये पृच्छति कथं घण्टाद्वयं सर्वान् उपविश्यति साध्यमेव नास्ति किल सर्वे मिस् इति वदति कारणं संस्कृतस्य प्रयोगः अस्ति किल सम्यक् सर्वेषां कृते उपयोगाय भवति इति वदामि अद्य आरभ्य इतः गच्छामः संस्कृतेन सम्भाषणम् अहं किञ्चित् जानामि अन्येषां कृते पाठयामि दीर्घजनानां कृते एव पाठयामि बालकानां कृते पाठयामि तादृशं वयं कुर्मः चेत् निश्चयेन अस्माकं भारतं वसुधैव कुटुम्बकं गुरुस्थाने भवति वा न वा वयं सर्वे गुरवः महोदय उक्तवान् किल गुरुः इति उक्तवान् किल गुरुः इति पदं अपि अस्ति तस्य स्नानं कर्तुमेव गुरुः भवति बालकः भवति किन्तु पाठनसमये पठामि अद्य सप्तककाराणां स्मारणं मम समीपे स्मरणम् आवश्यकं तत् स्मारितव्यं तावदेव अतः ददामः स्वीकुर्मः ददामः आकाशं पतितं तोयं यदा गच्छति सागरात् पुनर्गच्छति अतः यद्यद् वयं स्वीकुर्मः तत्सर्वं समाजाय दद्मः भारतमातुं जनार्दनयोः अहं प्रणामं समर्प्य भवन्तः सर्वेषां कृते अपि शुभं भूयात् नमस्ते धन्यवादः धन्यवादः महोदय अस्माकं अय्यप्पमन्दिरतः अस्माकं संस्कृत अध्ययनकेन्द्रतः अस्माकं पवै सहस्रमुखेषु संस्कृतस्य कार्यकर्तॄणाम् एकं लघु उपहारम् उपायन्ति मम पुत्री भवती प्रायशः जानाति 8 वर्षपूर्वम् एकवारं दृष्टवती इदानीं सुभाषितानि सर्वाणि संस्कृत्वा प्रेषितवती तस्याः सुभाषितानि श्रुतवन्तः अधुना